अथ पञ्चदशोऽध्यायः। नारद उवाच। कर्मनिष्ठा द्विजाः केचित् तपोनिष्ठा नृपा परे। स्वाध्यायेऽन्ये प्रवचने ये केचित् ज्ञानयोगयोः। ज्ञाननिष्ठा यदेयानि कव्यान्यान्यन्तमिच्छता। दैवे च तद्भावे स्यादितरेभ्यो यथार्हतः। द्वौ दैवे पितृकार्ये त्रीणैकैकमुभयत्र वा। भोजेत्सु समृद्धोऽपि श्राद्धे कुर्यान्न विस्तरम्। देशकालोचितश्रद्धा द्रव्यपात्रार्हणानि च सम्यक् भवन्ति नैतानि विस्तरात् स्वजनार्पणात्। देशे काले च सम्प्राप्ते मुन्यन्नं हरिदैवतं श्रद्धया विधिवत्पात्रे न्यस्तं कामदुःखक्षयम्। देवर्षि पितृभूतेभ्य आत्मने स्वजनाय च अन्नं संविभजन् पश्येत् सर्वं तत्पुरुषात्मकम्। न दद्यादामिषं श्राद्धे न चाद्याद्धर्मतत्त्ववेत्। मुन्यन्नै स्यात्परा प्रीतिर्यथा न पशुहिंसया। नेतादृशपरो धर्मो नृणां सद्धर्ममिच्छताम्। न्यासो दण्डस्य भूतेषु मनोवाक्कायजस्य यः। एके कर्ममयान् यज्ञान् ज्ञानिनो यज्ञवित्तमः। आत्मसंयमनेनीह जुह्वति ज्ञानदीपिते। द्रव्ययज्ञैर्यक्ष्यमाणं दृष्ट्वा भूतानि बिभ्यति। एष मा करुणो हन्यादतज्ञो यशुध्रुवम्। तस्माद्दैवोपपन्नेन मुन्यन्नेनापि धर्मवेत्। सन्तुष्टो हरः कुर्यान्नित्यनैमित्तिकी क्रियः। विधर्मः परधर्मश्च आभास उपमाच्छलः। अधर्मशाखाः पञ्चेमा धर्मज्ञो धर्मवत् त्यजेत्। विधर्मः परधर्मश्च आभास उपमाच्छलः। अधर्मशाखाः पञ्चेमा धर्मज्ञो धर्मवत् त्यजेत्। धर्मवादो विधर्मः स्यात् परधर्मोऽन्यचोदितः। उपधर्मस्तु पाखण्डो दम्भो वा शब्दमिश्चलः। यस्त्विच्छया कृतः पुंभिराभासो ह्याश्रमात् पृथक्। स्वभावविहितो धर्मः कस्य निष्ठप्रशान्तये। धर्मार्थमपि नेहेत यात्रार्थं वा धनो धनम्। अनीहानीहमानस्य महाहेरिव वृत्तिदा। सन्तुष्टस्य निरीहस्य स्वात्मारामस्य यत्सुखम्। कुतस्तत्कामलोभेन धावतोऽर्थे हयादिशः। सदा सन्तुष्टमनसः सर्वः सुखमयादिशः। शर्कराकण्टकादिभ्यो यथोपानत्पदशिवम्। सन्तुष्टः केन वा राजन्न वर्तेतापि वारिणा। औपस्थ्य जेह्वयः कार्पण्यात् गृहपालायते जनः। असन्तुष्टस्य विप्रस्य
तेजो विद्या तपो यशः सर्वतीन्द्रियलौल्येन ज्ञानं चैवावकीर्यते कामस्यान्तं चक्षुर्भ्यां क्रोधस्यैतत्फलोदयात् जनो याति न लोभस्य जित्वा भुक्त्वा दिशो भुवः पंडिता बहो राजन् बहुज्ञः संशयच्छिदः सदसस्पतयोऽप्येके असन्तोषात् पतन्त्यदः असङ्कल्पाद्येत्कामं क्रोधं कामविवर्जनात् अर्थानर्थेक्षया लोभं भयं तत्त्वावमर्शनात् अन्वीक्षिक्या शोकमोहौ दम्भं महदुपासया योगान्तरायान्मौनेन हिंसां कायाद्यनीहया कृपया मुतजं दुःखं दैवं जह्यात् समाधिना आत्मजं योगवीर्येण निद्रां सत्त्वनिषेवया रजस्तमस्य सत्त्वेन सत्त्वं चोपशमेन च एतत्सर्वं गुरो भक्त्या पुरुषो यञ्जसा जयेत् यस्य साक्षात् भगवते ज्ञानदीपप्रदे गुरौ मर्त्या सद्विश्रुतं तस्य सर्वं कुञ्जरशौचवत् एष वै भगवान् साक्षात् प्रधानपुरुषेश्वरः योगेश्वरिर्मृग्याङ्घ्रिर्लोकोऽयं मन्यते नरम् षड्वर्गसंयमैकान्तः सर्वा नियमचोदनः तदन्ता यदि नो योगानावहेयुष्यमावहः यथा वार्तादयो ह्यर्था योगस्यार्थं न बिभ्रते अनर्थाय भवेयुस्ते पूर्तमिष्टं तथा सतः यश्चित्तविजये यत्तः स्यान्निस्सङ्गो परिग्रहः एको विविक्तशरणो भिक्षुर्भिक्षामिताशनः देशे शुचौ समे राजं संस्थाप्यासनमात्मनः स्थिरं समं सुखं तस्मिन्नासीत्तर्ज्वङ्ग ओमिति प्राणापानौ सन्निरुन्द्यात् पुरकुम्भकरे चकैः यावन्मनस्त्यजेत्कामान् स्वनासाग्रनिरीक्षणः यतो यतो निस्सरते मनः कामहतं भ्रमात् ततस्तत उपाहृत्य हृदि सुन्द्यार्च्छनेर्बुधः एवमभ्यसतश्चित्तं कालेनाल्पीयसा यतेः अनिशं तस्य निर्वाणं यात्यनिन्दनवह्निवत् कामादिवीरणाविद्धं प्रशान्ता किल वृत्तियात् चित्तं ब्रह्म सुखस्पृष्टं नैवोत्तिष्ठेत कर्हि चेत् यप्रव्रज्य गृहात् पूर्वं त्रिवर्गावपनात् पुनः यदि सेवेत तान् भिक्षुः स वै वान्ताश्यपत्रपः यैस्वदेह स्मृतो नात्मा मर्त्यो विकृमि भस्मसात् त एनमात्मसात् कृत्वा श्लाघयन्ति ह्यसत्तमः गृहस्थस्य क्रियात्यागो व्रतत्यागो वटोरपि तपस्विनो ग्रामसेवा भिक्षोरिन्द्रियलोलता
आश्रमापसदाह्येते खल्वाश्रमविडम्बकः देवमाया विमूढांस्तानुपेक्षेतानुकम्पया आत्मानं चेद्विजानीयात् परं ज्ञानधुताशयः किमिच्छन् कस्य वा हेतोर्देहं पुष्णाति लम्पटः आहुःशरीरं रथमिन्द्रियाणि हयानभीषन्मन इन्द्रियेशम् वर्त्मानि मात्रा दिषणां च सूतम् सत्त्वं बृहद्बन्धुरमीश सृष्टम् अक्षं दशप्राणमधर्मधर्मौ चक्रे विमानं रतिनं च जीवम् धनुर्हितस्य प्रणवं पठन्ति शरं तु जीवं परमेव लक्ष्यम् रागो द्वेषश्च लोभश्च शोकमोहौ भयं मदः मानोऽवमानो सूया च माया हिंसा च मत्सरः रजप्रमादक्षुन्निद्रा शत्रवस्त्वेव मादयः रजस्तमप्रकृतयः सत्त्वप्रकृतयः क्वचित् यावन्नृकाय रथमात्मवशोपकल्पम् दत्ते गरेष्टचरणार्चनया निशातम् ज्ञानासिमाच्युतबलो दददस्तशत्रुः स्वाराज्यतोष्ट उपशान्त इदं विजह्यात् नो चेत् प्रमत्तमसदिन्द्रियवाजिसूता नित्वोत्पथं विषयदस्युषु निक्षिपन्ति तेनस्य वत्सहयसूतममुं तमोन्दे संसारकूप उर्मृत्युभये क्षिपन्ति प्रवृत्तं च निवृत्तं च द्विविधं कर्म वैदिकम् आवर्तेत प्रवृत्तेन निवृत्तेनाश्नुते मृतम् हिंस्रं द्रव्यमयं काम्यमग्निहोत्राद्यशान्तिदम् दर्शश्च पूर्णमासश्च चातुर्मास्यं पशुसुतः एतदिष्टं प्रवृत्ताख्यं हुतं प्रहुतमेव च ऊर्तं सुरालयारामकूपाजिव्यादिलक्षणम् द्रव्य सूक्ष्मविपाकश्च धूमो रात्रिरपक्षयः अयनं दक्षिणं सोमो दर्श औषधिविरुदः अन्नं रेत इति क्ष्मेष पितृयानं पुनर्भवः एकैकस्येनानुपूर्वं भूत्वा भूत्वेह जायते निषेकादिश्मशानान्तैः संस्कारैः संस्कृतो द्विजः इन्द्रियेषु क्रियायज्ञान् ज्ञानदीपेषु जुह्वति इन्द्रियाणि मनस्युर्मौ वाची वैकारिकं मनः वाचं वर्णसमाम्नाये तमोङ्कारे स्वरेण्यसेत् ओङ्कारं बिन्दौ नादेतं
तं तु प्राणे महत्यमुम्। अग्निः सूर्यो दिवा प्राह्नः शुक्लो राकोत्तरं स्वराट्। विश्वश्च तेजसप्राज्ञस्तूर्य आत्मा समन्वयात्। देवयानमिदं प्राहुर्भूत्वा भूत्वानुपूर्वशः। आत्मयाद्युपशान्तात्मा ह्यात्मस्थो न निवर्तते। य एते पितृदेवानामयने वेदनिर्मिते। शास्त्रेण चक्षुषा वेद जनस्थोऽपि न मुह्यते। आदावन्ते जनानां सत् बहिरन्तः परावरम्। ज्ञानं ज्ञेयं वचो वाच्यं तमो ज्योतिस्त्वयं स्वयम्। आबादितोऽपि ह्याभासो यथा वस्तुतया स्मृतः। दुर्घटत्वादेन्द्रियकं तद्वदर्थविकल्पितम्। क्षित्यादीनामिहार्थानां छाया न कथमापि न संगातो विकारोऽपि न पृथङ्नान्वितो मृषा। धातवो वयवित्वाच्च तन्मात्रावयवैर्विना न स्युर्ह्यसत्यवयविन्यसन्न वयवोऽन्ततः। स्यात् सादृश्यभ्रमस्तावत् विकल्पे सति वस्तुनः। जाग्रत्स्वापौ यथा स्वप्ने तथा विनिषेधता। भावाद्वैतं क्रियाद्वैतं द्रव्याद्वैतं तथात्मनः। वर्तयन् स्वानुभूत्येह त्रिन्स्वप्नान्दुनुते मुनिः। कार्यकारण वस्त्वैक्यमर्शनं पटतन्तुवत्। अवस्तुत्वाद्विकल्पस्य भावाद्वैतं तदुच्यते। यद्ब्रह्मणि परे साक्षात् सर्वकर्मसमर्पणं। मनोवाक्तनुभिः पार्थ क्रियाद्वैतं तदुच्यते। आत्मजाया सुतादीनामन्येषां सर्वदेहिनां। यत्स्वार्थकामयोरैक्यं द्रव्याद्वैतं तदुच्यते। यद्यस्य वा निषिद्धं स्यात् येन यत्र यतो नृप। स तेनेहेत कर्माणि नरो नान्यैरनापरे। एतैरन्येष वेदोक्तैर्वर्तमानस्वकर्मभिः। गृहेऽप्यस्य गतिं यायात् राजंस्तद्भक्तिमान् नरः। यथा हि योऽयं नृपदेवदुस्त्यजादापद्गणादुत्तरतात्मनः प्रभोः। यत्पादपङ्केरुहसेवया भवान् हर्षनिर्जितदिग्गजक्रतुन्। अहं पुरा भवं कश्चित् गन्धर्व उपबर्हणः। नाम्नातीते महाकल्पे गन्धर्वाणां सुसम्मतः। रूपपेशलमाधुर्य सौगन्ध्य प्रियदर्शनः। स्त्रीणां प्रियतमो नित्यं मत्तस्तु पुरुलम्पटः। एकदा देवसत्रे तु गन्धर्वाप्सरसां गणः। उपहूता विश्वशृग्भिर्हरिगाथोपगायने। अहं च गायंस्तद्विद्वान् स्त्रीभिः परिवृतो गतः। ज्ञात्वा विश्वसृजस्तन्मे हेलनं शेपुरोजसा। याहि त्वं क्षुद्रतामाशु नष्टश्रीकृतहेलनः।
तावद्दास्यामहं यज्ञे तत्रापि ब्रह्मवादिनां शुश्रूषयानुषङ्गेण प्राप्तोऽहं ब्रह्मपुत्रताम्। धर्मस्ते गृहमेधीयो वर्णितः पापनाशनः गृहस्थो येन पदवीमञ्जसा न्यासिनामियात्। यूयं नृलोके बत भूरिभागा लोकं पुनाना मुनयो वियन्ति। येषां गृहाणा वसतीति साक्षात् गूढं परं ब्रह्म मनुष्यलिङ्गम्। स वा अयं ब्रह्म महद्विमृग्यम् कैवल्यनिर्वाणसुखानुभूतिः। प्रियसुहृद्वः खलु मातुलेय आत्मार्हणीयो विधिकृद्गुरुश्च। न यस्य साक्षात् भवपद्मजादिभिः रूपं धिया वस्तुतयोपवर्णितम्। मौनेन भक्त्योपशमेन पूजितः प्रसीदतामेष सात्वतां पतिः। श्रीशुक उवाच इति देवर्षिणा प्रोक्तं निशम्य भरतर्षभः पूजयामास सुप्रीतः कृष्णं च प्रेमविह्वलः। कृष्णपार्थावुपामन्त्र्य पूजितप्रेयो मुनिः श्रुत्वा कृष्णं परं ब्रह्म पार्थः परमविस्मितः। इति दाक्षायणीनां ते पृथग्वंशा प्रकीर्तितः देवासुरमनुष्याद्या लोका यत्र चराचरः। इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुचरिते युधिष्ठिरनारदसंवादे सदाचारनिर्णयो नाम पञ्चदशोऽध्यायः। श्रीनिरञ्जनशास्त्रीपुत्रेण कृष्णदत्तशास्त्रेण स्वपूर्वजानां तथा च पितोः निरञ्जनशास्त्रेणां पुण्यस्मृतिरूपेण भगवत्कृपया निर्मिते श्रीप्रद्युम्न बद्रीनाथशास्त्रेण शुभाशीषैरलङ्कृते श्रीमद्भागवत मूलश्लोकसंहितापारायणे सप्तमस्कन्धः श्रीकृष्णार्पणमस्तु। इति सप्तमः स्कन्धः समाप्तः।